आयुष्यमारोग्यमावीदाच्यो भावनः महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठति। ओम सहना भवतु ओम सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम सहस्रशीर्षं देवं विश्वाक्षं जीवितापतिं विश्वत्वाश्वरीं शाश्वतगं शिवमच्युतं नारायणं महाध्येयं विश्वात्मानं पारायणं नारायणपरो ज्योतिर्मात्मा नारायणः परः नारायणपरब्रह्मं तत्त्वं नारायणः परः यच्च किञ्चिज्जगत्वर्यं दृश्यते श्रूयतेऽपिह। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो